अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। उत्तरप्रदेशस्य गोण्डास्थलं निकषा सञ्जातं रेल दुर्घटनायाः अनन्तरं तत्र साहाय्योद्धारकार्याणि समाचर्यमाणानि। गतदिने चण्डीगढ़ डिब्रूगढ़ एक्सप्रेस इति रेलयानस्य पट्टिकातः अवतीर्णकारणेन 3 यात्रिणः मृताः, 30 च व्रणिताः जाताः। देशे प्रवर्तितानां नूतनापराधिकविधीनां विरोधे प्रस्तावम् उपस्थापयेत् ममता बनर्जी प्रशासनम्। केन्द्रीयमन्त्री सुकान्त मजूमदारः उक्तवान् राज्यप्रशासनं नैव सन्दत्ते एतस्य संवैधानिकाधिकारम्। टीएमसी इति प्रशासनं कुर्वदस्ति संविधानस्य उल्लङ्घनम् अथ अपमाननम्। आरक्षणं विरुध्य बांग्लादेशे आक्रोशः। हिंसाचरणे साम्प्रतं यावत् प्रायः 19 जनाः मृत्युम् उपगताः। देशस्य अनेकेषु भागेषु अन्तर्जालसेवाः पिनद्धाः। प्राशासनिकवृत्त्यवसरेषु आरक्षणावसानस्य अभियाचनासम्बद्धमस्ति प्रकरणम्। संयुक्तराज्य अमेरिका देशे डोनाल्ड ट्रम्प इत्येषः अद्य स्वीकुर्यात् राष्ट्रपतिपदस्य प्रत्याशित्वं। सम्बोधनेन समम् अवसितं स्यात् चतुर्दिनात्मकं नेशनल कन्वेन्शन इति सम्मेलनं। तत्रैव बराक ओबामा उक्तवान् राष्ट्रपतिपदस्य प्रत्याशित्वम् आलक्ष्य पुनः विचारं कुर्यात् बाइडेन इत्येषः। केरल, तेलंगाना, गुजरात राज्यानि समेत्य अनेकेषु राज्येषु वृष्टिः। कोङ्कण, गोवा, आन्ध्रप्रदेश, छत्तीसगढ़ राज्येषु अद्य अपि अस्ति प्रचण्डवृष्टिपातस्य सञ्चेतना। महिलेशिया चषक प्रतियोगितायाः अद्य प्रभृति भवेत् श्रीलङ्कादेशे समारम्भः। हरमनप्रीत इत्येतस्याः नायकत्वे भारतीयं दलं सम्मुखीकुर्यात् पाकिस्तानदलम्। अथ वार्ताः विस्तरेण। उत्तरप्रदेशस्य गोण्डा जनपदस्य झिलाही इति रेलस्थानस्य समीपे गतदिने चण्डीगढ़ डिब्रूगढ़ एक्सप्रेस इति यानस्य दुर्घटना जाता। रेलयानस्य एतस्य 7 कक्षाः रेलमार्गात् अवतीर्णाः आसन्। दुर्घटनायाम् एतस्यां 3 यात्रिणां मृत्युः अभवत्, बहवः च व्रणिताः जाताः। घटनायाः अनन्तरं यथाशीघ्रं दुर्घटनाग्रस्ताः यात्रिणः चिकित्सालयं यावत् प्रापिताः आसन्। अवशिष्टाः च यात्रिणः स्वगन्तव्यं प्रति प्रेषिताः आसन्। तत्र रेलपट्टिकायाः निर्माणोद्धारकार्यम् अपि अधुना प्रवर्तमानमस्ति। केन्द्रीयमन्त्री पश्चिमबङ्गालराज्यस्य च भाजपाध्यक्षः सुकान्त मजूमदार इत्यसौ आपराधिकविधित्रयस्य समीक्षणाय 7 सदस्यीयायाः विशेषसमितेः संरचनपरस्य पश्चिमबङ्गालप्रशासनस्य निर्णयस्य निन्दां कृतवान्। सः उक्तवान् संविधाने लोकसभा राज्यसभयोः पारितङ्गतानां विधीनां समीक्षायाः कथमपि विधानं नास्ति। इत्थं भूता कापि समितिः एतेषां 3 विधीनां समीक्षणं कर्तुं न शक्नोति। केन्द्रीयमन्त्री सुकान्त मजूमदार इत्यसौ उक्तवान् यत् पश्चिमबङ्गालराज्यस्य टीएमसी प्रशासनं संविधानस्य हननपरम् अपमानपरं च कार्यं करोति इति। केंद्रीय सरकार द्वारा पास किया हुआ कोई कानून जो लोकसभा और राज्यसभा में पास हो चुका है, उसको कोई ऐसी कमेटी जांच ही नहीं कर सकती। संविधान में इसका कोई प्रावधान ही नहीं है। आप संविधान को वायलेट कर रहे हैं। कानून के चेहरे में या कानून की दृष्टि में जो संदिग्ध अपराधी है उनको दिया जा रहा है कि न्याय संहिता में न्याय है कि नहीं, ये ढूंढने के लिए। नीट यूजी इति परीक्षासम्बद्धाः याचिकाः अवलम्ब्य शीर्षन्यायालयेन गतदिने वादश्रवणं समाचरितम्। अत्रान्तरे प्रवेशपरीक्षाभिकरणं तेन निर्दिष्टं यत् परीक्षासु स्वच्छाचारं समानेतुं नीट यूजी इति परीक्षायाः परिणामाः केन्द्रानुगुणं नगरानुगुणं च शनिवासरं यावत् अभिकरणस्य वेबफलके यथाशीघ्रं प्रकाशिताः स्युः। एतस्मिन् प्रकरणे अग्रिमं वादश्रवणं जुलै मासस्य 22 दिनाङ्के समाचरिष्यते इति अवधेयम्। तत्रैव प्रकरणे वादश्रवणात् प्राक् केन्द्रीयान्वेषणाभिकरणेन पटनानगरस्य अखिल भारतीय चिकित्सा संस्थानस्य
चत्वारः चिकित्सकाः निगडिताः। चतुर्षु अपि चिकित्सकेषु प्रश्नपत्राणाम् उत्तरनिर्माणपरः आरोपः अस्ति। अवधेयं यत् नीट प्रश्नपत्रप्रकरणे केन्द्रीयान्वेषणाभिकरणेन साम्प्रतं यावत् 42 संख्याकाः आरोपिणः निगडिताः सन्ति। राष्ट्रपतिभवनमवलम्ब्य प्रकाशितस्य प्रकाशनविभागस्य कहानी राष्ट्रपति भवन की इत्याख्यं पुस्तकं गतदिने लोकार्पितं गतम्। एतस्मिन् पुस्तके राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः एकवर्षात्मकभाषणानाम् अथ राष्ट्रपतिभवनेन सम्बद्धानां कथानां सङ्ग्रहः अस्ति। प्रकाशनविभागेन पुस्तकमेतत् विशेषतः बालाः ध्यात्वा लिखितमस्ति, येन बालाः सारल्येन एव राष्ट्रपतिभवनस्य, राष्ट्रपतिसचिवालयस्य अथ राष्ट्रपतेः भूमिकाविषये, कार्यविषयेषु च सरलभाषायां सूचनाः प्राप्नुयुः। अत्रान्तरे एतेषां पुस्तकानाम् ई-बुक् इति संस्करणमपि विमोचितं गतम्। विदेशसचिवः विक्रम मिसरी इत्येषः अद्य आरभ्य द्विदिवसात्मिकीं भूटानदेशस्य आधिकारिकयात्रां कुर्यात्। विदेशसचिवत्वेन कार्यभारसम्भालनस्य अनन्तरं तदीया एषा प्रथमा विदेशयात्रा स्यात्। विदेशमन्त्रालयस्य अनुसारं यात्रावधौ विदेशसचिवः भूटानदेशस्य राज्ञं मेलिष्यति। एतदतिरिच्य विक्रम मिसरी इत्येषः भूटानदेशस्य प्रधानमन्त्रिणं, विदेशसचिवं, विदेशप्रकरणानाम् अथ विदेशव्यापारमन्त्रिणं समेत्य अन्यवरिष्ठाधिकारिणः अपि मेलिष्यति। सममेव विदेशसचिवद्वयमपि भारत-भूटान-विकास-सहयोग-वार्ता योजनावार्ता इत्येतस्याः मन्त्रणायाः सहाध्यक्षताम् अपि करिष्यति। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालकः डॉक्टर मोहनराव भागवत इत्येषः गतदिने झारखण्डराज्यस्य गुमलास्थले ग्रामस्तरीयकार्यकर्तृसम्मेलने सम्मिलितः अभवत्। अत्रान्तरे सः बिशुनपुरस्थले आयोजितं कार्यक्रमम् उद्घाट्य कार्यकर्तॄन् सम्बोधितवान्। विकासभारतीम् अथ कार्यकर्तॄन् प्रशंसन् डॉक्टर मोहन भागवतः उक्तवान् यत् कोरोनाकालानन्तरं विश्वं स्वीकरोति यत् भारतस्य स्वभावं स्वीकृत्य एव समेषां विकासः सम्भवः इति। कोरोना के बाद दुनिया ये जान गई है कि रास्ता अब भारत के पास है। हमने सब प्रयोग 2000 साल में कर लिए, उससे सुख नहीं मिलता, उससे शांति नहीं स्थापित होगी। वो तो भारत का परंपरागत तरीका है, वही है। तो जैसे मैंने कहा कि शहर में प्रभाव जिसका है वो आपको चाहिए और आपका जो स्वभाव है वो शहर वालों को चाहिए। वैसे दुनिया में जिसका प्रभाव है वो भारत को चाहिए और भारत का स्वभाव दुनिया को चाहिए। तो अपने काम से हम पूर्ण बनेंगे, सबको पूर्ण बनाएंगे। ये संकल्प लेकर हमारा ये काम चल रहा है, उसको आप जारी रखिए। हम सब लोग साथ हैं, कहीं भी हो, अपने अपने जगह एक ही प्रकार का काम कर रहे हैं और एक दूसरे की मदद के लिए सदा तत्पर है। उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगी आदित्यनाथस्य निर्देशानन्तरम् आरक्षिप्रशासनं कावडयात्रायाः सुगमसञ्चालनमालक्ष्य युद्धस्तरे सज्जतां समाचरति। ध्येयं यत् कावडयात्रा जुलै मासस्य 22 दिनाङ्कतः समारभते। अतः मुख्यमन्त्री योगी आदित्यनाथः कावडयात्रायाः मार्गं सुविधायुतं निर्मातुम् आदिष्टवान् अस्ति। प्रतिवर्षं कावडयात्रिणां समेधमानां संख्यां ध्यात्वा सर्वाः व्यवस्थाः प्रबन्धाः च सजवं विधीयमानाः सन्ति। भाजपादलस्य पत्रकारवार्तावधौ भाजपादलीयः राष्ट्रीयः प्रवक्ता सुधांशु त्रिवेदी विपक्षम् आक्षिप्तवान्। सः संयुक्तराज्यअमेरिकायाः पूर्वराष्ट्रपतौ डोनाल्ड ट्रम्प इत्यस्मिन् जातमाक्रमणम् उदाहृत्य राजनेतॄणां सुरक्षाविषये प्रश्नचिह्नम् उपस्थापितवान्। डोनाल्ड ट्रम्प के ऊपर हत्या का अटेम्प्ट हुआ जिसमें वो बाल बचे। राजनीतिक दल अपने तात्कालिक राजनीतिक स्वार्थ में, शॉर्ट टर्म पॉलिटिकल बेनिफिट के लिए हिंसा और हत्या के शब्दों का प्रयोग करना चाहते हैं। एक दुखद परंतु चिंताजनक बात यह है कि प्रधानमंत्री श्री नरेंद्र मोदी जी के विरुद्ध इस प्रकार के शब्दों का प्रयोग
और मैं साफ शब्दों में कहूंगा, हिंसा के लिए उकसाने वाली भाषा निरंतर प्रयोग की जा रही है। तत्रैव सुधांशुः त्रिवेदी राहुल गान्धिम् उद्दिश्य कथितवान् यत् राजनीतिः प्रतिस्पर्धा च यथास्थानं भवेताम्। परं प्रधानमन्त्रिणे मोदिने प्रयुक्ताः अपशब्दाः कथमपि न स्वीकार्याः। एतादृशानाम् अपशब्दानां प्रयोगः सर्वथा अवरोधनीयः। असम राज्यस्य मुख्यमंत्री हिमंता बिश्व शर्मा राज्ये इस्लाम मतावलम्बिनां वर्धमानां जनसंख्याम् आलक्ष्य चिन्तां प्रकटितवान्। सः उक्तवान् यत् 1,50,अधिक-1900तमे वर्षे असम राज्ये इस्लाम मतावलम्बिनां जनसंख्या केवलं प्रतिशतं 14 मिता आसीत्, या हि अधुना संवृद्ध्य प्रायः प्रतिशतं 40 मिता जाता। सः उक्तवान् यत् जनसांख्यिकीयं परिवर्तनम् अस्मभ्यं राजनीतिकः विषयः न अपितु अस्तित्वविषयः अस्ति इति। भारतीयेन ऋतुविभागेन आगामि 5 दिनानि यावत् केरलराज्ये अतिवृष्टेः संभावना प्रकटिता अस्ति। राज्यस्य सर्वजनपदेषु सततम् अतिवृष्टेः संभावना अस्ति। गुरुवासरे कोट्टायम् इत्यतः कासरगोड पर्यन्तं 10 जनपदेषु नारङ्गवर्णीया सञ्चेतना प्रकाशिता आसीत्। तत्रैव तिरुवनन्तपुरं, कोल्लम, पथानामठ्ठिका, अलपुझा इत्येतेषु जनपदेषु पीतवर्णीया सञ्चेतना अस्ति। प्रदेशे जायमानया वृष्ट्या अधोवर्तिषु क्षेत्रेषु स्थितिः जलौघवत् जायमाना अस्ति। बांग्लादेशे प्राशासनिकवृत्त्यवसरेषु आरक्षणव्यवस्थायां परिष्करणपराम् अभियाचनामालक्ष्य छात्राणां हिंसकप्रदर्शनम् अनारतं प्रवर्तमानमस्ति। एतस्मिन् प्रदर्शनावधौ साम्प्रतं यावत् 19 जनाः मृताः, अनेके अन्ये च व्रणिताः जाताः। उग्रं प्रदर्शनं ध्यात्वा तत्र राजधान्यां ढाकानगरे अन्तर्जालसेवाः पिनद्धाः सन्ति। तावत् बांग्लादेशस्य प्रदर्शनप्रभावितेषु स्थलेषु विद्यालयाः, महाविद्यालयाः अपि पिहिताः सन्ति। अत्रान्तरे ढाकास्थितेन भारतीयोच्चायोगेन तत्र निवसद्भ्यः भारतीयनागरिकेभ्यः परामर्शाः प्रकाशिताः सन्ति। ऐषमः महिलैशिया चषक प्रतियोगितायाः समारम्भः अद्य प्रभृति श्रीलङ्कादेशस्य दाम्बुला क्रीडाङ्गणे भवेत्। प्रतियोगिताक्रमे भारतीयं दलं स्वीयां प्रथमां स्पर्धां पाकिस्तानदलेन समं खेलिष्यति। अवधेयं यत् भारतीयं दलं हरमनप्रीत इत्येतस्याः नायकत्वे ऐषमः 8मं वारं विजयं प्राप्तुं क्रीडाङ्गणे अवतरिष्यति। एतस्याः प्रतियोगितायाः निर्णायकचक्रीया स्पर्धा जुलै मासस्य 28 दिनाङ्के खेलिष्यते। एतद् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।